श्रीपरमात्मने नमः अथ नवमोऽध्यायः श्रीभगवानुवाच इदन्तु ते गुह्यतमम् प्रवक्ष्याणसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्षसे शुः राजविद्या राजगुह्यम् पवित्रमिदमुत्तमम् प्रत्यक्षावगमम् धर्म्यम् सुभम् कर्तुमव्ययम् अश्रद्धधानाः पुरुषाद्धर्मस्यास्य परन्तप अभप्राप्यमाम् निवर्तन्ते मृत्युसंसारवर्त्मनि मया तमिदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतादि न चाहं तेष्वस्थितः न च मत्स्थानि भूतादिपश्य मे योगमैश्वरम् भूतभृन्न च भूतस्थो ममात्मा भूतभावनः यथाकाशस्थितो नित्यम् वायुः सर्वत्र महान् तथा सर्वाणि भूतानि मस्तानि व्यवधारय सर्वभूतानि कौन्तेय प्रकृतिम् यान्तिमामिकाम् कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम् प्रकृतिम् स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमम् कृत्स्नम् अवशम् प्रकृतेर्वशात् न च माम् तानि कर्माणि निबध्नन्ति धनञ्जय उरासीनवदासीनम् असक्तम् तेषु कर्मसु मयाध्यक्षेण सूयते सचराचरम् हेतुनादेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति माम् मूढामानुषीम् तनुमाश्रितम् परम् भावमजानन्तो मम भूतमहेश्वरम् मोघाशा मोघकर्माणो मुघा मोघज्ञानाविचेतसः राक्षसीमासुरीञ्च प्रकृतिम् मोहिनीम् श्रिता महात्मा नस्तु माम् पार्थ दैवीम् प्रकृतिमाश्रिता भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम् सततम् कीर्तयन्तो माम् यतन्तश्च दृढव्रता नमस्यन्तश्च माम् भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतोमुखम् अहम् क्रतुरहम् यज्ञ स्वधाहमहमौषधम् मन्त्रोऽहमहमेवाज्यम् अहमग्निरहम्भुतम् पिताहमस्य जगतो माता धाता पितामहः वेद्यम् पवित्रमोङ्काररुप्सामयजुरेव च गतिर्भर्ता प्रभुः साक्षी निवासः शरणम् सुहृत् प्रभव प्रलयस्थानम् निधानम् बीजमव्ययम् अथाम्यहमहं वर्षम् निगृह्णाम्युत्सृजामि च अमृतम् चैव मृत्युश्च सदसच्चाहमर्जुन ैविद्या माम् सोमपाः पूतपापा यज्ञैरिष्ट्वा स्वर्गतिम् प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिविदेव भोगान् एतम् भुक्त्वा स्वर्गलोकम् विशालम् क्षीणे पुण्ये मर्त्यलोकम् विशन्ति एवम् रयि धर्ममनुप्रपन्ना गतागतम् कामकामा लभन्ते अनन्याश्चिन्तयन्तो माम् ये जना पर्युपासते तेषाम् नित्याभियुक्तानाम् योगक्षेमम् वहाम्यहम् येऽप्यन्यदेवता भक्ता यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त्यविधिपूर्वकम् अहम् हि सर्वयज्ञानाम् भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वे ते यान्ति देवव्रता देवान् पितॄन् यान्ति पितृव्रताः पित्रु भूतानि यान्ति भूते च यान्ति मद्याजिनोऽपि माम् पत्रम् पुष्पम् फलम् तोयम् यो मे भक्त्या प्रयच्छति तदहम् भक्त्युपरुतम् अश्नामि प्रयतात्मनः यत्करोषि यदश्नासि यज्जुहोषि तदासि यत् यत्तपस्यसि कौन्तेयत्तत्कुरुष्वमदर्पणम् शुभाशुभफलैरेवम् मोक्ष्यसे कर्मबन्धनैः सन्न्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि समोऽहम् सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रियः ये भजन्ति तु माम् भक्त्या मयिते ते शुचाप्यहम् अपि चेत् सुदुराचारो भजते मामनन्यभा साधुरेव समन्तव्यः सम्यग्व्यवसितो हि सः शिप्रम् भवति धर्मात्मा शश्वच्छान्तिम् निगच्छति कौन्तेयप्रतिजानीहि न मे भक्तः प्रणश्यति माम् हि पार्थव्यपाश्रित्य येऽपि स्युः पापयोनयः स्त्रियो वैशास्त्रता शूद्रातेऽभियान्ति पराङ्गतिम् किम् पुनर्ब्राह्मणा पुण्या भक्ता राजर्षयस्तथा अनित्यमसुखम् इमं प्राप्य भजस्व माम् मन्मना भव मद्भक्तो मद्याजीमाम् नमस्कुरु मामेवैष्यसि युक्त्वैवम् आत्मानं मत्परायणः हरि ओम् नरः श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्याराजगुह्ययोगो नाम नवमोऽध्यायः श्रीकृष्णार्पणमस्तु हरये नमः हरये नमः हरये नमः